अद्य सोमवासरः। सा स्वगृहात् बहिः गच्छति। सा स्कन्धे एकं स्यूतं वहति। सूर्यः उष्णः, मार्गः च शान्तः अस्ति। सा मन्दिरम् अतिक्रम्य गच्छति। विपणिः वर्णैः परिपूर्णः अस्ति। सा नारङ्गं, सेबं, द्राक्षाफलं, कदलीफलं च क्रीणाति। विक्रेता मन्दहासेन केचन पुष्पाणि अपि योजयति। सा तस्मै धन्यवादः इति वदति। सा शनैः शनैः प्रत्यागच्छति। तस्याः स्यूतं पूर्णमस्ति। एषा सारिका शान्ता, सन्तुष्टा च।